ओम नमो वेङ्कटेशाय नमस्कारम ई रोज वीडियो श्रीश्यामलादेवि कवचम् ॐ श्रीदेव्युवाच साधु साधु महादेव कथयस्व महेश्वर येन सम्पद्विराने साधकानां जयप्रदम् विना जपं विना होमं विना मन्त्रं विना सुतिं यस्य यस साधको धरणीपतिः श्रीभैरव उवाच शृणुदेवि प्रवक्ष्यामि मातङ्गीकवचं परम् गोपनीयं प्रयत्नेन मौनेन जपमाचरेत् कवचं दिव्यं सर्वरक्षाकरं ऋणां कवित्वं च महत्त्वं च गजावाजिसुतादयः शुभदं सुखदं नित्यम् अणिमादिप्रदायकम् ब्रह्मविष्णुमहेशानां तेषाम् महेश्वरी श्लोकार्धं श्लोकमेकं नायस्तु सम्यक् नरः तस्य हस्ते सदैवास्ते राजलक्ष्मीरसंशयः साधकः श्यामलां ध्यायन् कमलासनसंस्थितः योनिमुद्रां करे बध्वा सिक्ति ध्यानपरायणः कवचम् तु पठेद्यस्तु तन्यः स्युः सर्वसम्पदः पुत्रपौत्रादिसम्पत्तिरं ते मुक्तिश्च शास्वती ब्रह्मरन्ध्रम् सदा मन्त्रनायिका ललाटं रक्षतां नित्यं कदम्बेसि सदा मम भ्रुवौ सुमुखी, अव्या नेत्रे च वैणिकी वीणावती नासिकां च मुखं रक्षतु मन्त्रिणी सङ्गीतयोगिनी दन्तान् अव्या दोषौ सुखप्रिया चुबुकम् पातु मे स्यामा जिह्वां सायां महेश्वरी कर्णा देवी स्तनौ काली पातु मुखं, नीपप्रिया सदा रक्षेत् उदरं मम सर्वदा प्रियङ्करी प्रियव्यापी रक्षतु मुद्रिणी स्कन्धौ रक्षतु सर्वाणि भुजौ मे पातु मोहिनि कटिं पातु प्रधाने पातु पादौ च पुष्पिणि अपादमस्तकं श्याम पूर्वे रक्षतु पुष्टिदा उत्तरे त्रिपुरारक्षेद्विद्या रक्षतु पश्चिमे विजया दक्षिणे पातु मेधा रक्षतु वानले प्राज्ञा रक्षतु नैऋत्यं वायव्यां सुभलक्षणा, ईशान्यं रक्षता देवी मातङ्गीशुभकारिणि ऊर्ध्वं पातु सदा देवी देवानां हितकारिणि पाठले पातु मां नित्या वासुकी विश्वरूपिणि अकारादिक्षकारान्तमातृकारूपधारिणि अपादमस्तकम् पायादष्टमातृस्वरूपिणि अवर्गसम्भवा ब्राह्मी मुखं रक्षतु सर्वदा कवर्गस्तातु माहेशी पातु दक्ष तथा च वर्गस्तातु कौमारी सायान्नेनानकं भुजं दक्षपादं समाश्रित्य टवर्गं पातु वैष्णवी तवर्गजन्मवाराही पायान्ने वामपादकम् तथापवर्गजेन्द्राणि पातु सर्वदा यवर्गस्थातु चामुण्डा हृदोर्मूले च चा मे तथा हृदादिपाणिपादान्ता जरराननसञ्ज्ञिकम् चिण्डिका च स वर्गस्था रक्षताम् मम सर्वदा विशुद्धं कण्ठमूलं तु रक्षता थोडशस्वराः ककारादिरकारान्ता द्वादशार्जं भुजं। मणिपूरं साधिपान्ता दशवर्णस्वरूपिणि स्वाधिष्ठानं तु षत्रम् बादिलान्तस्वरूपिणि वादिशान्तस्वरूपा व्यान्मूलाधारं चतुर्दलम् हंसाधमज्जाद्विदळम् भ्रुवोर्मध्यं सदावतु अकारादिक्षकारान्त मातृका बीजरूपिणी मातङ्गी मां सदारक्षेदापादतलमस्तकम् मन्त्रं मन्त्रम् धारये द्वामके भुजे कण्ठे वाधारयेद्यस्तु न वै देवो महेश्वरः तं दृष्ट्वा देवताः सर्वाः प्रणमन्ति सुदूरतः तस्य तेजःप्रभावेन सम्यग्गन्तुम् न शक्यते इन्द्रादीनाम् लभेतृत्वम् भूपतिर्वशगो भवेत् वाक्सिद्धिजायते तस्य अणिमाद्यष्टसिद्धयः अज्ञात्वा कवचं देव्याः श्यामलाम् योजपेन्नरः तस्यावश्यम् तु सा देवी योगिनी भक्षयेत्तनुम् इह लोके सदा दुःखम् अतो दुःखी भविष्यति सदा मूको मन्त्रसिद्धिन्न विद्यते गुरुपादौ नमस्कृत्या यथा भवेत् भवेत्सुदीहि तथा तु कवचम् दिव्यः सफलम् गुरुसेवया इह लोके नृपो भूत्वा पठेन्मुक्तो भविष्यति बोधयेत्परिशिष्याय दुर्जनाय सुरेश्वरि निन्दकाय कुशीलाय शक्तिहिंसावराय च यो ददाति न सिद्धेतमातङ्गीकवचं शुभम् न देयं सर्वदा भद्रे प्राणैः कण्ठगतैरपि दोप्यतरं गोप्यं गोह्याद्गुह्यतमं महतु गुरुः सुशिष्याय गुरुभक्तिपराय गुरु च శివే నష్టే గురు గురౌ నష్టే నష్టన ఇది శ్రీ శక్తి తంత్ర మహాదవే శ్రీ శ్యామల కవచం సంపూర్ణం మరిన్ని శ్లోకాలతో నెక్స్ట్ వీడియో కలుద్దాం ధన్యవాదములు